सुकृतं सुकृतं मा देवेषु देवेषु मा सुकृतं सुकृतं मा देवेषु सुकृतमिति सुकृतम् देवेषु देवेषु मा देवेषु ब्रूतात् ब्रूतात् देवेषु मा देवेषु ब्रूतात् देवेषु ब्रूतात् ब्रूतात् देवेषु देवेषु ब्रूतादिति ब्रूतात् देवेषु देवेषु ब्रूतादिति ब्रूतादिति ब्रूतात् ब्रूतादिति देवेभ्यो देवेभ्य इति ब्रूतात् ब्रूतादिति देवेभ्यः इति देवेभ्यो देवेभ्य इति देवेभ्य एवैव देवेभ्य इति देवेभ्य एव देवेभ्य एवैव देवेभ्यो देवेभ्य एवैनमेनमेव देवेभ्यो देवेभ्य एवैनम् एवैनमेनमेवैवैनमेनमेवैवैनमा एनमेनमेनमा वेदयति वेदयत्येनमेनमा वेदयति आवेदयति वेदयत्यावेदयत्यन्मनु वेदयत्यावेदयत्यनु वेदयत्यन्मनु वेदयति वेदयत्यन्वेदमेनमनु वेदयति वेदयत्यन्वेदम् अन्वेदमेनमन्वन्वे